ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिदाश्च रजनीर्बहुशो निनाय निद्रात्यौसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक्ब्राह्मकल्प जनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदप्तमधुना स्ववयोद्धरूपम् एकं परार्धमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति चत्वजठरं संयुः तदेमे कार्णवमास विश्वं तथैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुत्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादि सदा किलादौ दिव्या प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्रा किल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनाथ विबुध्य सत्वं जलगर्भशायिन् विलोक्यन् लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदात्थ सृष्टिं तदत्वदीयादयिनाभिरान्द्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेदम्भोरुह कुड्मलन्ते कले परातोय पथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्त्वान्दमलन्यकृन्तात् सम्फुल्लपत्रे निधरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्मा विधिराविरासीत् त्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः आनन्दभूमा मम रोगराशिं निरुन्धिवातालय वास विष्णु नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनं स्थितस्कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुजत्था उदितमित्यनालोकयन् ददीक्षण कुतूहलात् प्रतिदिशो विवृत्ताननः
चतुर्वदनतामगात् विगसदष्टदृष्टयम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेष कमलोदरे महदि निस्सहायो ह्यहं कुतस्विदिदम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्रात्वना स्वयोगफलविद्यया समवरूढवान् प्रौढदेहि त्वदीयमतिमोहनं न तु कले परं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिफलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधि पन्थोलसत्प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्ततृषा व्यचष्टपरितुष्टधीर्भुगजभोग भागाश्रयं किरीडमकुटोलसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुबरिवीतपीताम्बरं कलाय कुसुमप्रभं कलोतलोलसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शित प्रसुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषिदिष्टयादृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिण वर्णित स्वगुणबं हि मा पाहि माम् लभस्व भुवनत्रयी रचन दक्षताम् अक्षताम् गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे तुदीर्य ग्राम क्रमाददा मुदित चेतसौ वेधसं शतं कृत तपस्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपो बलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कंपितं पयसि पंगज वायुना भवद्बल विजृंभितः भवनपातसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो कुरु मरुत्पुराधीश्वर त्वमाशु परिपाहि मां कुरु दयोक्षितैरीक्षितैः नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्तिदफलोद्ध भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् तास्नूनि भूरुहमयानि तथा तिरश्चां जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मदिरागविकोपभीतिम् अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थ विधानदूनः तेने त्वदीय चरण स्मरण विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूय सनातन मुनिं च सनत्कुमारं
ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्न वाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकतेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशावयता च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च तद्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्ट भयताकृति रुद्रसङ्गसम्भूर्यमाण भुवनत्रय भीतचेताः मामा प्रजा सृज तपश्चर मङ्गलायेत्याच्छष्टतं कमलभूद्भवतिरीतात्मा तस्यात् सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नत कर्दमञ्च वाणीं विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनककतक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः गुर्वन्निजानन गणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानुन्नपायमत देहमजो विभज्य स्त्री पुंसभावमभजन्मनु तद्वधूभ्यां ताप्याञ्च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धि रोगान् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकम् सनगादिना वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञैः श्रेयः काननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृशून् भवनौ विविक्षून् त्वास्तौ जयन्स्तान् विजयोऽप्यरुन्धा तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रेच्छेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष ककेश्वरां सार्पितचारुबाहुः
आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो स्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रीभिर्मा उपेतमित्यात कृपण्यकादिः त्वदीयभृत्या तव काश्यपात्तौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्या समुद्बाधनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वकशिपुकिलैः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्षमगासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वात् विनदन् कदावान् ततो जलेशात् सदृशं भवन्तं निशम्य पभ्राम गवेष्ययं त्वां भक्तैकतृषस्य सकृपानिधि त्वं निरुन्धिरोगान् मरुदालयेश नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहवतारवर्णनं भूम्युद्धरणवर्णनं च स्वायाम्भुवो मनुरथो जनसर्गशीलः स्वायाम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्ना स्रष्टारमापशरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगव्यचिन्तेत् हा हा विभो जलमहन्यबिबं पुरस्तात् अद्याभिमज्जति मही हिमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुडात् समभवस् शिशुकोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशस् समजृम्भतास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरकात् सगसूनुभिस्वैः कोऽसावचिन्त्य महिमा किडिरुत्थितो मे नासापुढात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जित घोरघोरं तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशय विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन् मुनीन् शिशिरयन्नवतेरि तत्त्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम्
भ्राम्यतिमिङ्गिलकुलङ्कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आगम्पयन् वसुमती मगवेश्यस्त्वं दृष्टवाथ दैत्यहतकेन रसातलान्ते सवेशितां झटिति कूडकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिकेटान् दंष्ट्राङ्कुरेण वसुधां मदधाः सलीलम् अभ्युद्धरन्नथ ध्रान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिक बीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् किरीडावराकवपुरीश्वरः पाहि रोगात्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद भवदन् वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमभिनिन्दं तव बलं समायावि विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्राप्तधरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृगयिति हसन्तं बहुतरैः तुरुक्तैर्विध्यन्तन् दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि सकितां स्वेन महसा वयोधावाधाय प्रसभमुदयुक्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नदगतः नियुद्धेन क्रीडन् घटघटरवो घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्यासन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिन् स्तव खलु कदयान् दित्तिभुवः गदाघाताद् भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्यस्त्वन् तनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुत्तं त्वां समतनोत् गलन्माये मायास् त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विदत घनरोषान्ध मनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिनन्दमसुरम्
स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपादप्रमथितः गलत्रक्तो वक्त्रादपदतृषिभिः श्लाघितहतिः तदा त्वामुद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वच्चिच्छन्दो रोमस्वपि कुशगणः चक्षुषि क्रुद्धम् चतुर्होतारोघ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृत तावगाङ्घ्रियुग्मः समनुः पङ्कजः सम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र कदमाख्यः द्रुहिणचाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं त्वमायुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोलसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृतायस्तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स मनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदो बदिष्टः समगात्स्कर्दममागति प्रतीक्षं मनुनोपहृदाञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्शन निवृत्तो तस्यां दृढशुश्रूषणया दधौ प्रसादं स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पतेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत्
निजभर्तृपिरा भवन्निषेवा निरतायां मतदेवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादि जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् नारायण किल गुरो भगवन् नमस्ते नारायण किल गुरो भगवन् नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मदिरिह गुणसक्ता बन्धकृद्देष्वसक्ता त्वमृत कृदु परुन्दे भक्तियोगस्तु शक्तिं महदनु महदनुकमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृति महदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दक्षाक्षि पूरुष पञ्चविंशग इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयम् यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपातैरासनात्यैर्मतङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनात्यैः मयि सुरसरिदुद्योगप्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्जितार्थैः कुटुम्बं प्रतिदिनं मनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति झठरखिनो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत् एव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधपोपगामी मयि निहितमकामं कर्म पथार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या
पदाम्भोज भक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्वभक्तिम्। इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते।